भारतीयनववर्षारम्भः जायमानः अस्ति एव। तर्हि अद्य एतस्मिन् विषये एव प्रसिद्धः ज्योतिर्विद् डॉक्टर मधुसूदनमिश्रः एतस्मिन् विषये विज्ञापयेत् यत् किमस्ति स्वारस्यं भारतीयनववर्षारम्भस्य। वस्तुतः वर्षस्य तु सम्बन्धः मानवव्यवहारेण वर्तते। इदानीं भारतीयकालमानस्य या परम्परा, तस्यां परम्परायां मुख्यतया ये राजानः आसन् तैः स्वीये स्वीये समये काचन परम्परा प्रारब्धा। ताश्च परम्पराः वर्षरूपेण आरब्धा। तत्रापि एकः नियमः, यस्तावत् राजा स्वीये समये सम्पूर्णां प्रजां ऋणमोचनं कृतवान् सैव राजा शकस्य प्रारम्भाय अनुमतः वर्तते। तादृशस्तु एकः युधिष्ठिरः, शालिवाहनः, विक्रमादित्यः इत्येते तावत् आसन्। तत्र तेषु एकः यः क्रमः वर्तते वर्षस्य, स तु बहु प्रसिद्धः वैक्रमाब्दः अस्ति। तस्य वस्तुतः सञ्चालकः अथवा प्रवर्तकः वयं ब्रूमः विक्रमादित्यसमये उज्जयिनीनगरतः तस्य कालः आसीत्, समयस्य एव। परन्तु कालान्तरे वयं पश्यामः सौरगणनापेक्षया तस्य व्यवहारः मानवजीवने अत्यन्तं गरीयः आसीत्। सूर्यगत्या सञ्चालितस्य कालमानस्य श्रेष्ठत्वम् अस्माभिः उच्यते। तदरीत्या वैक्रमाब्दः प्रसिद्धः। ईसातः 50 प्रागेव इति अस्माकं वैक्रमाब्दस्य प्रारब्धः। तदनन्तरं कालान्तरे तस्य गतिः आरब्धा। अतः पुनः शालिवाहनकाले शालिवाहनशकोपि वैक्रमाब्दानन्तरं 35 अर्थात् ईस्वीयवर्षस्य 8 तस्य प्रवृत्तिः जाता। इत्थं व्यवहारे अस्माकं तु त्रयाणां प्रयोगः, वैक्रमाब्दः, शकाब्दः, आधुनिकख्रीष्टाब्दः इत्येते त्रयः पक्षाः प्राप्यन्ते। परन्तु भारतीय या परम्परा वर्तते, भारतीयायां परम्परायां मुख्यतया सौरपक्षस्य या गणना सा तु वैक्रमाब्देन, चान्द्रपक्षस्य या गणना सा तु शकाब्देन, ईस्वीय व्यवस्थया या गणना सा जनवरी मासेन भवति। वैज्ञानिकता का अस्ति, सूर्यस्य मेषराशौ संक्रमणकाले अयं वर्षारम्भः। चैत्रस्य प्रथमे एव दिवसे लङ्कानगर्याम् उदयाच्च भानोः तस्यैव वारे प्रथमं बभूव मधोः सितादेः दिनमासवर्ष युगादिकानां युगपत् प्रवृत्तिः इति आचार्य भास्करस्य वचनं शिरोमणौ प्राप्यते। अतः सृष्टेः अयं प्रथमदिवसः विद्यते इति धिया अयमेव वर्षारम्भकालः इति शास्त्रे निर्णीतः। अतः इयं तु अत्यन्तं वैज्ञानिकरीतिः अस्माकं कालगणनायाः वर्तते इत्येव निवेदयामि। अस्तु, वस्तुतः वैक्रमाब्दः अथवा शकाब्दः इति तत्र प्रसिद्धतमौ तत्र एवं वर्षमानौ इति अहं ज्ञातुकामः। वस्तुतः नाम नववर्षारम्भः यः साम्प्रतं जायमानः तस्य नाम विक्रमाब्देन सह सम्बन्धविशेषः। तर्हि परन्तु शकाब्दस्य अपि तथैव नाम वैशिष्ट्यम् उच्यमानं भवति सर्वत्र। तर्हि द्वयोः मध्ये यदि तत्र वैज्ञानिकता अधिका नाम कस्य, तर्हि भवतः किम् तत्र अभिमतम्? वस्तुतः कालगणनाक्रमे उभौ पक्षौ समानौ एव, परन्तु वैक्रमाब्दे तु मुख्यतया सूर्यस्य मेषसङ्क्रमणं मुख्यमस्ति। सूर्यः यस्मिन् दिने मेषराशौ संक्रमति तत्तु सौरमानापेक्षया तस्य प्रारब्धं भवति वैक्रमाब्दस्य। परन्तु चैत्रशुक्लप्रतिपदि सृष्टिप्रारम्भदिवसे अस्माभिः शकारम्भः क्रियते। वैज्ञानिकतायाः यदि प्रश्नः भवति चेत् तत्क्रमे व्यावहारिकदृष्ट्या अस्माभिः शकाब्दः गृह्यते। तत्तु प्रायशः जनानां तिथीनां गणनाप्रसङ्गे सौकर्यम् आयाति इति कृत्वा तिथीनां गणना अङ्गुलिमाध्यमेन भवति। सौरमाध्यमेन आंशिकगणनाक्रमे प्रायशः सौकर्यं न भवति। सूर्येण कियन्मितेन कालेन एकः अंशः पूरितः इति गणनासौकर्यं नास्ति इति व्यवहारे किञ्चित् काठिन्यं भजते। अत एव वैक्रमाब्दस्य वैज्ञानिकता अत्यन्तं प्रासङ्गिकी, परन्तु व्यावहारिकगणनया तिथीनां गणनया च शकाब्दः इदानीं सर्वकारैः अङ्गीक्रियते। अतः चान्द्रसौर्योः समन्वयं विधाय, वैक्रमाब्दशकाब्दयोः समन्वयं विधाय अस्माभिः अयं व्यवहारः प्रचाल्यते।
परंतु यदि भारतीय खगोलशास्त्र दृष्ट्या ब्रूमः तर्हि वैक्रमाब्दस्य काचित् विशिष्टा परंपरा। यतो हि सिद्धांतेषु गुरोः संक्रमणवशात् बृहस्पतेर्मध्यम राशि भोगात् संवत्सरं सांघितिकाः वदन्ति अयं नियमः अस्ति। स च बृहस्पतिः यस्मिन् वैक्रमाब्दे अर्थात सूर्यस्य मेषराशितः मीनराशि पर्यन्तं संक्रमिते यावन्मिते काले बृहस्पतिः राशिसञ्चरणं करोति सैव संवत्सरः। स च अयं संवत् शब्दः संवत्सर शब्दस्य मूलविशेषः। यथा अस्माकं शास्त्रेषु अस्ति रहस्यमेतद् देवानां न देयं यस्य कस्यचित् सुपरीक्षित शिष्याय देयं वत्सरवासिने। प्रायशः रहस्य विद्यानां ज्ञानं वत्सराय दीयते स्म, वत्सराय शिष्याय दीयते स्म। आशयः कः? यं शिष्यम् एकवर्षपर्यन्तं भवद्भिः दृष्टं वर्तते, यः शिष्यः दृष्टः वर्तते तस्मै एव शिष्याय ज्ञानं देयं। तदर्थं वत्सर शब्दः संवत्सर शब्दस्य अन्तर्निहितभूतः। अतएव गुरुशब्दस्य गुरुगत्या सूर्यगत्या चंद्रगत्या च यावत्पर्यन्तं वैक्रमाब्दस्य पूर्तिः भवति तावत्पर्यन्तं स शिष्यः अनुपालनीयः, तदनन्तरं रहस्यविद्याः प्रदेयाः। अतः वैज्ञानिकता अपि अस्ति, धार्मिकी भावना अपि अस्ति, तयोः समन्वयोपि अस्ति इति प्रायशः त्रयाणां पक्षानां समन्वयः भारतीयकालगणनायां दृश्यते। एवं तर्हि विक्रमाब्दस्य नाम एषा आसीत् विशेषता। भारतीयं तत्र नववर्षम् अत्र भवद्भ्यः सर्वेभ्यः मङ्गलं तत्र आविष्कुर्यात्, माङ्गल्यम् इतोपि अधिकम् आविष्कुर्यात्। अतीव ज्ञानवर्धकः आसीत् संवादः एषः।